युव जनानां योजनाय ते एवं अत्यन्तं रणनीति रूपेण ते कार्यं कुर्वन्ति चेत् तेषामेव मन्त्रिमण्डले विद्यमानाः अस्माकं शिक्षामन्त्रिणः मान्य धर्मेन्द्र प्रधान महोदयाः अपि एतादृशाः एव ते अहं तु इदानीं संस्कृतक्षेत्रे कार्यं कृतवान् इति कारणेन भवतां सर्वेषां तपसः पुण्यफलम् अहम् इदानीम् अनुभवन् अस्मि अत्र भारतीय शिक्षा समितौ कार्यं करोमि तद् भवतां सर्वेषां प्रयत्नस्य परिश्रमस्य पुण्यम् अहं प्राप्तवान् तावदेव तत्र इदानीम् एतेभ्यः केभ्यश्चित् मासेभ्यः कार्यकरणसमये प्रतिपदं महोदयस्य सूक्ष्मेक्षिका सूक्ष्मदृष्टिः अपि च मूलं किम् इति ते तत्क्षणं गृह्णन्ति ते प्रथमदिने एव एकं प्रश्नं पृष्टवन्तः मेने छात्रों के रोजगार एम्प्लायबिलिटी अमन्त एम्प्लायमेंट कैसे बढ़ेगा एकं प्रश्नं पृष्टवन्तः प्रथमदिने एव ये देखना चाहिए तदनन्तरम् अहं चिन्तयामि संस्कृतक्षेत्रस्य अत्यन्त मूलभूत विषयः एषः अद्य यदि संस्कृतक्षेत्रे किञ्चित् पैराडाइम शिफ्ट आवश्यकम् संस्कृतक्षेत्रे एकं नव परिवर्तनम् अपेक्षितम् संस्कृतज्ञानम् अस्माकं सर्वेषामपि चिन्तने आमूल परिवर्तनम् अत्यन्त मूलगामी परिवर्तनम् एतदेव अपेक्षितम् किं तत् किं वयं यत् जानीमः तत् पाठनाय वयं स्मः वयं यान् ग्रन्थान् पाठयितुमिच्छामः तान् ग्रन्थान् पाठयितुम् एते पाठ्यक्रमाः सन्ति आम् सत्यम् तदर्थमपि अस्ति परन्तु तदेव वा चिन्त्यताम् अस्माकम् प्राध्यापकानाम् अस्माकम् प्रथमम् कर्तव्यम् भवति अस्माकम् छात्राणाम् भविष्यम् उज्ज्वलम् भवेत् यः शास्त्री आचार्य पठनानन्तरम् तदनन्तरम् सः कुत्र गच्छेत् तस्य आजीविका अवसरः कः अस्माभिः तादृश पाठ्यक्रमः करणीयः येन पाठ्यक्रमेण अस्माकं प्रत्येकं छात्रः आजीविका रहितः न भवेत् राष्ट्रजीवनस्य सर्वक्षेत्रेषु सः गत्वा यशस्वी भवितुं शक्नुयात् जीवनस्य सर्वक्षेत्रेषु प्रवेशं कृत्वा तत्तत् क्षेत्रे विधिक्षेत्रं स्यात् वाणिज्यक्षेत्रं स्यात् सङ्गणकक्षेत्रं स्यात् शिक्षाक्षेत्रं स्यात् कस्मिन्नपि क्षेत्रे सः प्रविश्य संस्कृतच्छात्रः तत्र संस्कृतध्वजं प्रतिष्ठापयेत् शास्त्रध्वजं प्रतिष्ठापयेत् तथा अस्माकं छात्राः अस्माभिः सज्जीकर्तव्याः तदर्थं तथा अस्माकं पाठ्यक्रमाः निर्मातव्याः यादृशच्छात्राणां निर्माणं करणीयं तादृशपाठ्यक्रमनिर्माणं करणीयम् भारतस्य भविष्यतः एकभारतस्य श्रेष्ठभारतस्य नवभारतस्य जगद्गुरुभारतस्य विश्वगुरुभारतस्य निर्माणाय यादृशाः जनाः अपेक्षिताः तादृशानां जनानां निर्माणाय तादृशाः पाठ्यक्रमाः संस्कृतविश्वविद्यालयेन इदानीं निर्मातव्याः तर्हि वयं कालबाह्याः न भवेम वयं कालसङ्गताः भवेम अपि च दशविंशतिवर्षाभ्यन्तरे संस्कृतक्षेत्रे नवपरिवर्तनं कर्तुं शक्नुयाम दूरगामी दृष्टिं मनसि निधाय संस्कृतप्राध्यापकाः वयं व्यक्तिगत आकाङ्क्षाः व्यक्तिगतविचाराः पार्श्वे स्थापयित्वा राष्ट्रविचारं मनसि निधाय उदात्तलक्ष्यं मनसि निधाय